इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी उक्तवान् यत् भारतस्य विदेशनीतेः प्रमुख मार्गदर्शक सिद्धान्तः तस्याः राष्ट्रियहितमस्ति। मुख्य निर्वाचन आयुक्त अन्य निर्वाचन आयुक्त विधेयकः 2023 लोकसभायां पारितः। मद्रास उच्च न्यायालयेन तमिलनाडु राज्यस्य शिक्षा मंत्रिणे के पोन्मुडी अथ तस्य पत्नी च असमान आपातिक सम्पत्त्याः प्रकरणे वर्षत्रयस्य कारावासः आदिष्टः। कश्मीरे चिल्लई कलान इति समारब्धम्। अपि च भारत दक्षिणाफ्रिकयोः मध्ये एकदिवसीय क्रिकेट श्रृंखलायाः तृतीयं निर्णायकद्वन्द्वं पार्ल नगरे सम्प्रति प्रचलति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री श्री नरेन्द्र मोदी उक्तवान् यत् भारतस्य विदेशनीतेः प्रमुख मार्गदर्शक सिद्धान्तः तस्याः राष्ट्रियहितमस्ति। ब्रिटन देशस्य समाचारपत्रेण फाइनेंशियल टाइम्स इत्यनेन सह साक्षात्कारे श्री मोदी उक्तवान् यत् एषा दृष्टिः परस्परहिताय समकालीन भू राजनीतिक जटिलतानां च आलोके देशैः सह भारतस्य संलग्नतां रेखाङ्कयति। श्री मोदी विदेशनीतेः व्यावहारिक दृष्टिकोणस्यापि समर्थनं कृतवान्। सः अवदत् यत् जगत् परस्परं सम्बद्धम् अपि च परस्पर आश्रितम् अस्ति। अमेरिका देशेन सह भारतस्य सम्बन्धविषये श्री मोदी उक्तवान् यत् द्वयोः देशयोः सहभागित्वम् 21तमे शतके उत्तम विश्वस्य निर्माणं करिष्यति। खालिस्तानी आतंकवादिनः गुरुपतवन्त सिंह पन्हु इत्यस्य हत्यायाः षड्यन्त्रे भारतस्य कथित भूमिकायाः विषये अमेरिकायाः आरोपविषये श्री मोदी उक्तवान् यत् अस्मिन् विषये यत् किमपि प्रमाणं भवति तत् सर्वकारः विचारयिष्यति। सः अवदत् यत् एतादृशाः कश्चन घटनाः भारत अमेरिकयोः सम्बन्धेषु प्रभावं न करिष्यन्ति। इस्राएल हमासयोः मध्ये प्रचलित युद्धस्य विषये श्री मोदी क्षेत्रे शान्तिं स्थापयितुं भारतस्य प्रतिबद्धतां पुनः अवदत्। साक्षात्कारे प्रधानमन्त्री वैश्विकस्तरस्य भारतस्य वर्धमानस्य भूमिकायाः विषये अपि चर्चां कृतवान्। श्री मोदिना विकासशीलानाम् अल्पविकसितानां च देशानां शिखर सम्मेलनस्य भारतद्वारा आतिथ्यविषये अस्मिन् वर्षे सितंबर मासे आफ्रिका संघस्य G20 समूहमध्ये सफलतया समावेशस्य च उल्लेखः कृतः। नियुक्ति सेवा शर्त कार्यकालैः संयुक्तः मुख्य निर्वाचन आयुक्त अन्य निर्वाचन आयुक्त विधेयकः 2023 लोकसभायां पारितः। अवधेयं यत् राज्यसभायाम् अयं विधेयकः पूर्वमेव पारितो वर्तते। एषः विधेयकः पूर्वनिर्वाचन आयोग विधेयकस्य स्थाने स्थास्यति। अस्मिन् विधेयके मुख्य निर्वाचन आयुक्तस्य अन्य निर्वाचन आयुक्तानां च नियुक्तिः, वेतनं, पदात् निष्कासन सम्बद्धाः प्रावधानाः समाविष्टाः सन्ति। विधेयकानुसारं चयनसमित्याः अनुशंसानाम् आधारेण मुख्य निर्वाचन आयुक्तस्य च नियुक्तिः राष्ट्रपतिना भविष्यति। चयनसमित्यां प्रधानमन्त्री, केन्द्रीय मन्त्रिमण्डलस्य एकः मन्त्री, लोकसभायाः विपक्षस्य नेता अथवा बृहत्तमस्य दलस्य नेता च भविष्यन्ति। विधेयकममुम् उपस्थापयन् विधिमन्त्री श्री अर्जुन राम मेघवालः अवदत् यत् अमुं विधेयकं मुख्य निर्वाचन आयुक्तस्य अन्य निर्वाचन आयुक्तानां च नियुक्तेः विषये सर्वोच्च न्यायालयस्य निर्देशानुसारम् आनीतं वर्तते। सः अवदत् यत् मुख्य निर्वाचन आयुक्तस्य अन्य निर्वाचन आयुक्तानां च वेतनं सर्वोच्च न्यायालयस्य न्यायाधीशानां वेतनसमानं भविष्यति। मद्रास उच्च न्यायालयेन तमिलनाडु राज्यस्य शिक्षा मंत्रिणे डीएमके दलस्य नेत्रे के पोन्मुडी अथ तस्य पत्नी च असमान आपातिक सम्पत्त्याः प्रकरणे वर्षत्रयस्य कारावासः अथ 50 लक्षरूप्यकाणां दण्डश्च आदिष्टः। अस्मिन् प्रकरणे न्यायालयेन 30 दिवसान् यावत् तयोः कारावासः स्थगितः। सर्वोच्च न्यायालये पुनर्परिशीलनस्य अनुमतिः अपि प्रदत्ता वर्तते। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूस् ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। नवदिल्ल्यां
श्री नरेंद्र मोदिना सह पूर्व प्रधानमंत्री एच.डी. देवेगौड़ा, कर्नाटकस्य पूर्व मुख्यमंत्री एच.डी. कुमारस्वामी तथा कर्नाटकस्य विधायकः एच.डी. रेवण्णश्च मिलितवन्तः। श्री मोदी उक्तवान् यत् देशस्य प्रगतौ श्री देवेगौडस्य अनुकरणीय योगदानस्य बहुमहत्त्वं प्रदत्तमस्ति। सः उक्तवान् यत् विविध नीतिगत विषयेषु श्री देवेगौडस्य विचाराः व्यावहारिकाः अथ भविष्यवादिनश्च सन्ति। केंद्र सर्वकारेण सूचितं यत् प्रधानमंत्री नगरीय आवास योजनान्तर्गतं देशे 1.9 कोटिरूप्यकाणां परियोजनानि स्वीकृतानि सन्ति। तेषु 78 लक्षगृहाणि सम्पन्नानि सन्ति। लोकसभायां प्रश्नस्य उत्तरं यच्छन् आवासीय नगरकार्याणां मन्त्री हरदीप सिंह पुरिणा उक्तं यत् केंद्र सर्वकारः राज्येभ्यः प्रदत्तानां परियोजना प्रस्तावानाम् आधारेण अस्थायी गृहेषु निवासिभिः सह नगरीय क्षेत्रेषु सर्वेषां योग्य लाभार्थिनां च गृह निर्माणार्थं सहायतां प्रददाति। अपरत्र हरदीप सिंह पुरिणा उक्तं यत् दिल्ली कोलकाता नगरयोः मध्ये आयुष्मान भारत योजनायाः कार्यान्वयनं कर्तुं सर्वकारः इच्छुकः अस्ति। सः अवदत् यत् एतयोः नगरयोः केंद्र प्रायोजितायाः स्वास्थ्य योजनायाः कार्यान्वयनार्थं लोकसभायाः अध्यक्षेण दिल्ली पश्चिमबंगस्य मुख्यमन्त्रिणोः कृते सभायां भागं ग्रहीतुं निर्देशाः दातव्याः। भाजपा दलस्य मनोज तिवारिणा उत्थापितस्य पूरकप्रश्नस्य उत्तरं दत्त्वा पुरी महोदयः केंद्र प्रायोजित योजनायाः कार्यान्वयनार्थं राज्य सर्वकारयोः अग्राहकत्वस्य अपि आलोचनम् अपि कृतवान्। कश्मीरे चिल्लै कलान् इति समारब्धम्। अस्मिन् समये तापमानं बहुषु स्थानेषु समागम बिन्दोरपि न्यूनी भवति। श्रीनगर, पहलगाम, काजीगुंड, कोकरनागेषु न्यूनतम तापमानं बहु न्यूनीभूतम्। ऋतुविज्ञान विभागेन अनुमितं यत् कश्मीरे आगामि दिनेषु शुष्क वायुः भविष्यति इति। तापमानस्य न्यूनतायाः कारणात् बहूनि जलस्रोतांसि मन्दगत्या जलपिण्डरूपेणम् आप्नुवन्ति। चिल्लै कलान् इति 40 दिवसानां तीव्रशीतकालः जनवरी मासस्य 31 एतत् समाप्तिं यास्यति। जम्मू संभागस्य डोडा मण्डले भद्रवाह उपत्यकायाः विभिन्न प्रदेशेभ्यः बृहत् संख्याकाः भक्ताः अद्य अक्षतकलशयात्रायां भागं गृहीतवन्तः। कलशयात्रायाः उत्सवे भागं ग्रहीतुं विशेषतया नालथी ग्रामस्य विशालशिलायां स्थिते प्राचीन हनुमान मन्दिरे पारंपरिक विविध वर्ण वस्त्राभूषण धारिण्यः महिलाः भक्ताश्च एकत्रिताः भूत्वा भगवतः हनुमतः कृपाशीर्वादं च प्राप्तवन्तः। ऋतुविभागेन जम्मू कश्मीरे लद्दाखे गिलगिट बाल्टिस्ताने मुजफ्फराबादे हिमाचल प्रदेशे उत्तराखण्ड राज्ये च अल्पवृष्टेः हिमपातस्य च संभावना ख्यापिता। विभागेन उक्तं यत् श्वः पंजाबे हरियाणायां चण्डीगढे दिल्ल्याम् अपि च उत्तर पश्चिमे राजस्थाने अल्पवृष्टेः अपि संभावना अस्ति। ऋतुविभागेन आगामि 15 दिनानां कृते पंजाबे हरियाणायाम् उत्तर प्रदेशे असम राज्ये मेघालये नागालैंड राज्ये मणिपुरे मिजोराम राज्ये त्रिपुरायाम् अपि च ओडिशायां विभिन्न क्षेत्रेषु घन धूमाच्छादनस्य संभावना ख्यापिता। उत्तर पश्चिमी अपि च पूर्व भारते आगामि 3 दिनेषु न्यूनतम तापमाने 2-3 डिग्री सेल्सियस इत्यावत् वृद्धेः अनुमानमस्ति। भारत दक्षिणाफ्रिकायोः मध्ये एकदिवसीय क्रिकेट श्रृंखलायाः तृतीयं निर्णायकद्वन्द्वं पार्ल नगरे सम्प्रति प्रचलति। अन्तिमसूचनायाः प्राप्तिं यावत् भारतम् 21 कन्दुकक्षेपचक्रे 4,100 धावनाङ्कैः सह क्रीडति स्म। पुनः मुख्यवार्ताः एकवारम्। प्रधानमंत्री श्री नरेंद्र मोदी उक्तवान् यत् भारतस्य विदेशनीतेः प्रमुख मार्गदर्शक सिद्धान्तः तस्याः राष्ट्रिय हितमस्ति। मुख्य निर्वाचन आयुक्त अन्य निर्वाचन आयुक्त विधेयकः 2023 लोकसभायां पारितः। मद्रास उच्च न्यायालयेन तमिलनाडु राज्यस्य शिक्षा मंत्रिणे के पोनमुडी अथ तस्य पत्नी च असमान आपातिक सम्पत्त्याः प्रकरणे वर्षत्रयस्य कारावासः आदिष्टः। कश्मीरे चिल्लै कलान् इति समारब्धम् अपि च भारत दक्षिणाफ्रिकायोः मध्ये एकदिवसीय क्रिकेट श्रृंखलायाः तृतीयं निर्णायकद्वन्द्वं पार्ल नगरे सम्प्रति प्रचलति इति वार्ताः।